अथ स्वर्णाकर्षण भैरवस्तोत्रम् विनियोगः। ॐ अस्य श्री स्वर्णाकर्षण भैरवस्तोत्रस्य मन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री स्वर्णाकर्षण भैरवदेवता ह्रीं बीजं क्लीं शक्तिः सह कीलकं मम दारिद्र्यनाशार्थे पाठे विनियोगः। मन्त्रः ॐ ऐं ह्रीं श्रीं आपदुद्धारणाय ह्रां ह्रीं ह्रूं अजामलवद्धाय लोकेश्वराय स्वर्णाकर्षणभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं। अथ स्तोत्रम्। नमस्ते भैरवेशाय ब्रह्मविष्णुशिवात्मने नमस्त्रैलोक्यवन्द्याय वरदाय वरात्मने रत्नसिंहासनस्थाय दिव्याभरणशोभिने दिव्यमाल्यविभूषाय नमस्ते दिव्यमूर्तये। नमस्ते नेकहस्ताय अनेकशिरसे नमः। नमस्ते नेकनेत्राय अनेकविभवे नमः। नमस्ते नेककण्ठाय अनेकांसायते नमः। नमस्ते नेकपार्श्वाय नमस्ते दिव्यतेजसे। अनेकायुधयुक्ताय अनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवी संयुक्ताय त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिव्यांगाय नमो नमः। नमोऽस्तु ते दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितमित्राय ते नमः। नमस्ते रुद्ररूपाय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तानां शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषितकामाय ते नमः। दीर्घमायास्वरूपाय महामायाय ते नमः। सृष्टिमायास्वरूपाय निसर्गसमयाय ते सुरलोकसुपूज्याय आपदुद्धारणाय च नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलने कर्मठाय अलक्ष्म्याः सर्वदा नमः। नमो अजामलवद्धाय नमो लोकेश्वराय ते स्वर्णाकर्षणशीलाय भैरवाय नमो नमः। मम दारिद्र्यविद्वेषणाय लक्ष्याय ते नमः। नमो लोकत्रयेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीभैरव नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नः आदिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते मन्त्ररूपिणे। नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे। नमो देवाय गुह्याय प्रचलाय नमो नमः। नमस्ते बालरूपाय परेषां बलशालिने। नमस्ते बालरूपाय परेषां बलनाशिने। नमस्ते स्वर्णसंस्थाय नमो भूतलवासिने। नमः पातालवासाय अनाधराय ते नमः। नमो नमस्ते शान्ताय अनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयेषु शोभिने। नमो नमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने। नमस्तेऽस्तु स्वरूपाय स्वर्णालङ्कारशोभिने। नमः स्वर्णाकर्षणाय स्वर्णाभाय नमो नमः। नमस्ते स्वर्णकण्ठाय स्वर्णाभाम्बरधारिणे। स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णभपादाय स्वर्णकाञ्ची सुशोभिने। नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने। नमस्ते स्वर्णभक्ताय कल्पवृक्षस्वरूपिणे। चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने। कल्पद्रुमाघः संस्थाय बहुस्वर्णप्रदायिने। नमो हेमाकर्षणाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव। पश्य मां करुणादृष्ट्या शरणागतवत्सल। श्रीमहाभैरवस्येदं स्तोत्रमुक्तं सुदुर्लभम्। मन्त्रात्मकं महापुण्यं सर्वेश्वर्यप्रदायकम्। यः पठेन्नित्यमेकाग्रं पातकैः स प्रमुच्यते। लभते महतीं लक्ष्मीमष्टैश्वर्यमवाप्नुयात्। चिन्तामणिमवाप्नोति धेनुकल्पतरुं ध्रुवम्। स्वर्णराशिमवाप्नोति शीघ्रमेव न संशयः। त्रिसन्ध्यं यः पठेत् स्तोत्रं दशावृत्त्या नरोत्तमः। स्वप्ने श्रीभैरवस्तस्य साक्षात् भूत्वा जगद्गुरुः। स्वर्णराशि ददात्यस्यै तत्क्षणं नात्र संशयः। अष्टावृत्त्या पठेद्यस्तु सन्ध्यायां वा नरोत्तमम्। लभते सकलान् कामान् सप्ताहान्नात्र संशयः। सर्वदा यः पठेत् स्तोत्रं भैरवस्य महात्मनः। लोकत्रयं वशीकुर्यादचलां लक्ष्मीमवाप्नुयात्। न भयं विद्यते क्वापि विषभूतादिसम्भवम्। म्रियते शत्रवस्तस्य अलक्ष्मीनाशमाप्नुयात्। अक्षयं लभते सौख्यं सर्वदा मानवोत्तमः। अष्टपञ्चाद्वर्णाढ्यो मन्त्रराजः प्रकीर्तितः। दारिद्र्यदुःखशमनः स्वर्णाकर्षणकारकः। य एन सञ्चयेद्धीमान् स्तोत्रं वा प्रपठेत् सदा। महाभैरवसायुज्यं सोऽन्तकाले लभेद्ध्रुवम्। अथ मन्त्रः। ॐ ऐं ह्रीं श्रीं आपदुद्धारणाय ह्रां ह्रीं ह्रूं अजामलवद्धाय लोकेश्वराय स्वर्णाकर्षणभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं। अथ स्तोत्रम्। नमस्ते भैरवेशाय ब्रह्मविष्णुशिवात्मने। नमस्त्रैलोक्यवन्द्याय वरदाय वरात्मने। रत्नसिंहासनस्थाय दिव्याभरणशोभिने। दिव्यमाल्यविभूषाय नमस्ते दिव्यमूर्तये। नमस्ते नेकहस्ताय अनेकशिरसे नमः। नमस्ते नेकनेत्राय अनेकविभवे नमः। नमस्ते नेककण्ठाय अनेकांसायते नमः। नमस्ते नेकपार्श्वाय नमस्ते दिव्यतेजसे। अनेकायुधयुक्ताय अनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवी संयुक्ताय त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिव्यांगाय नमो नमः। नमोऽस्तु ते दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितमित्राय ते नमः। नमस्ते रुद्ररूपाय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तानां शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषितकामाय ते नमः। दीर्घमायास्वरूपाय महामायाय ते नमः। सृष्टिमायास्वरूपाय निसर्गसमयाय ते सुरलोकसुपूज्याय आपदुद्धारणाय च नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलने कर्मठाय अलक्ष्म्याः सर्वदा नमः। नमो अजामलवद्धाय नमो लोकेश्वराय ते स्वर्णाकर्षणशीलाय भैरवाय नमो नमः। मम दारिद्र्यविद्वेषणाय लक्ष्याय ते नमः। नमो लोकत्रयेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीभैरव नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नः आदिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते मन्त्ररूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रचलाय नमो नमः। नमस्ते बालरूपाय परेषां बलशालिने नमस्ते बालरूपाय परेषां बलनाशिने नमस्ते स्वर्णसंस्थाय नमो भूतलवासिने नमः पातालवासाय अनाधराय ते नमः। नमो नमस्ते शान्ताय अनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयेषु शोभिने नमो नमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्तेऽस्तु स्वरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय नमो नमः। नमस्ते स्वर्णकण्ठाय स्वर्णाभाम्बरधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णभपादाय स्वर्णकाञ्ची सुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्ताय कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाघः संस्थाय बहुस्वर्णप्रदायिने नमो हेमाकर्षणाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणादृष्ट्या शरणागतवत्सल। श्रीमहाभैरवस्येदं स्तोत्रमुक्तं सुदुर्लभं मन्त्रात्मकं महापुण्यं सर्वेश्वर्यप्रदायकं यः पठेन्नित्यमेकाग्रं पातकैः स प्रमुच्यते लभते महतीं लक्ष्मीमष्टैश्वर्यमवाप्नुयात् चिन्तामणिमवाप्नोति धेनुकल्पतरुं ध्रुवम् स्वर्णराशिमवाप्नोति शीघ्रमेव न संशयः। त्रिसन्ध्यं यः पठेत् स्तोत्रं दशावृत्त्या नरोत्तमः स्वप्ने श्रीभैरवस्तस्य साक्षात् भूत्वा जगद्गुरुः स्वर्णराशि ददात्यस्यै तत्क्षणं नात्र संशयः। अष्टावृत्त्या पठेद्यस्तु सन्ध्यायां वा नरोत्तमम् लभते सकलान् कामान् सप्ताहान्नात्र संशयः। सर्वदा यः पठेत् स्तोत्रं भैरवस्य महात्मनः लोकत्रयं वशीकुर्यादचलां लक्ष्मीमवाप्नुयात् न भयं विद्यते क्वापि विषभूतादिसम्भवम् म्रियते शत्रवस्तस्य अलक्ष्मीनाशमाप्नुयात् अक्षयं लभते सौख्यं सर्वदा मानवोत्तमः। अष्टपञ्चाद्वर्णाढ्यो मन्त्रराजः प्रकीर्तितः दारिद्र्यदुःखशमनः स्वर्णाकर्षणकारकः य एन सञ्चयेद्धीमान् स्तोत्रं वा प्रपठेत् सदा महाभैरवसायुज्यं सोऽन्तकाले लभेद्ध्रुवम्। अथ मन्त्रः। ॐ ऐं ह्रीं श्रीं आपदुद्धारणाय ह्रां ह्रीं ह्रूं अजामलवद्धाय लोकेश्वराय स्वर्णाकर्षणभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं। अथ स्तोत्रम्। नमस्ते भैरवेशाय ब्रह्मविष्णुशिवात्मने नमस्त्रैलोक्यवन्द्याय वरदाय वरात्मने रत्नसिंहासनस्थाय दिव्याभरणशोभिने दिव्यमाल्यविभूषाय नमस्ते दिव्यमूर्तये नमस्ते नेकहस्ताय अनेकशिरसे नमः नमस्ते नेकनेत्राय अनेकविभवे नमः नमस्ते नेककण्ठाय अनेकांसायते नमः नमस्ते नेकपार्श्वाय नमस्ते दिव्यतेजसे अनेकायुधयुक्ताय अनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवी संयुक्ताय त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिव्यांगाय नमो नमः। नमोऽस्तु ते दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितमित्राय ते नमः। नमस्ते रुद्ररूपाय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तानां शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषितकामाय ते नमः। दीर्घमायास्वरूपाय महामायाय ते नमः। सृष्टिमायास्वरूपाय निसर्गसमयाय ते सुरलोकसुपूज्याय आपदुद्धारणाय च। नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलने कर्मठाय अलक्ष्म्याः सर्वदा नमः। नमो अजामलवद्धाय नमो लोकेश्वराय ते स्वर्णाकर्षणशीलाय भैरवाय नमो नमः। मम दारिद्र्यविद्वेषणाय लक्ष्याय ते नमः। नमो लोकत्रयेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीभैरव नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नः आदिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते मन्त्ररूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रचलाय नमो नमः। नमस्ते बालरूपाय परेषां बलशालिने नमस्ते बालरूपाय परेषां बलनाशिने नमस्ते स्वर्णसंस्थाय नमो भूतलवासिने नमः पातालवासाय अनाधराय ते नमः। नमो नमस्ते शान्ताय अनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयेषु शोभिने नमो नमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्तेऽस्तु स्वरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय नमो नमः। नमस्ते स्वर्णकण्ठाय स्वर्णाभाम्बरधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णभपादाय स्वर्णकाञ्ची सुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्ताय कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाघः संस्थाय बहुस्वर्णप्रदायिने नमो हेमाकर्षणाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणादृष्ट्या शरणागतवत्सल। श्रीमहाभैरवस्येदं स्तोत्रमुक्तं सुदुर्लभं मन्त्रात्मकं महापुण्यं सर्वेश्वर्यप्रदायकं यः पठेन्नित्यमेकाग्रं पातकैः स प्रमुच्यते लभते महतीं लक्ष्मीमष्टैश्वर्यमवाप्नुयात् चिन्तामणिमवाप्नोति धेनुकल्पतरुं ध्रुवं स्वर्णराशिमवाप्नोति शीघ्रमेव न संशयः। त्रिसन्ध्यं यः पठेत् स्तोत्रं दशावृत्त्या नरोत्तमः। स्वप्ने श्रीभैरवस्तस्य साक्षात् भूत्वा जगद्गुरुः। स्वर्णराशि ददात्यस्यै तत्क्षणं नात्र संशयः। अष्टावृत्त्या पठेद्यस्तु सन्ध्यायां वा नरोत्तमम्। लभते सकलान् कामान् सप्ताहान्नात्र संशयः। सर्वदा यः पठेत् स्तोत्रं भैरवस्य महात्मनः। लोकत्रयं वशीकुर्यादचलां लक्ष्मीमवाप्नुयात्। न भयं विद्यते क्वापि विषभूतादिसम्भवम्। म्रियते शत्रवस्तस्य अलक्ष्मीनाशमाप्नुयात्। अक्षयं लभते सौख्यं सर्वदा मानवोत्तमः। अष्टपञ्चाद्वर्णाढ्यो मन्त्रराजः प्रकीर्तितः। दारिद्र्यदुःखशमनः स्वर्णाकर्षणकारकः। य एन सञ्चयेद्धीमान् स्तोत्रं वा प्रपठेत् सदा। महाभैरवसायुज्यं सोऽन्तकाले लभेद्ध्रुवम्। अथ मन्त्रः। ॐ ऐं ह्रीं श्रीं आपदुद्धारणाय ह्रां ह्रीं ह्रूं अजामलवद्धाय लोकेश्वराय स्वर्णाकर्षणभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं। अथ स्तोत्रम्। नमस्ते भैरवेशाय ब्रह्मविष्णुशिवात्मने नमस्त्रैलोक्यवन्द्याय वरदाय वरात्मने रत्नसिंहासनस्थाय दिव्याभरणशोभिने दिव्यमाल्यविभूषाय नमस्ते दिव्यमूर्तये। नमस्ते नेकहस्ताय अनेकशिरसे नमः। नमस्ते नेकनेत्राय अनेकविभवे नमः। नमस्ते नेककण्ठाय अनेकान् सायते नमः। नमस्ते नेकपार्श्वाय नमस्ते दिव्यतेजसे। अनेकायुधयुक्ताय अनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवी संयुक्ताय त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिव्यांगाय नमो नमः। नमोऽस्तु ते दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितमित्राय ते नमः। नमस्ते रुद्ररूपाय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तानां शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषितकामाय ते नमः। दीर्घमायास्वरूपाय महामायाय ते नमः। सृष्टिमायास्वरूपाय निसर्गसमयाय ते सुरलोकसुपूज्याय आपदुद्धारणाय च नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलने कर्मठाय अलक्ष्म्याः सर्वदा नमः। नमो अजामलवद्धाय नमो लोकेश्वराय ते। स्वर्णाकर्षणशीलाय भैरवाय नमो नमः। मम दारिद्र्यविद्वेषणाय लक्ष्याय ते नमः। नमो लोकत्रयेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीभैरव नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नः आदिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते मन्त्ररूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रचलाय नमो नमः। नमस्ते बालरूपाय परेषां बलशालिने नमस्ते बालरूपाय परेषां बलनाशिने नमस्ते स्वर्णसंस्थाय नमो भूतलवासिने नमः पातालवासाय अनाधराय ते नमः। नमो नमस्ते शान्ताय अनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयेषु शोभिने नमो नमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्तेऽस्तु स्वरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय नमो नमः। नमस्ते स्वर्णकण्ठाय स्वर्णाभाम्बरधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णभपादाय स्वर्णकाञ्ची सुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्ताय कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाघः संस्थाय बहुस्वर्णप्रदायिने नमो हेमाकर्षणाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणादृष्ट्या शरणागतवत्सल। श्रीमहाभैरवस्येदं स्तोत्रमुक्तं सुदुर्लभं मन्त्रात्मकं महापुण्यं सर्वेश्वर्यप्रदायकं यः पठेन्नित्यमेकाग्रं पातकैः स प्रमुच्यते लभते महतीं लक्ष्मीमष्टैश्वर्यमवाप्नुयात् चिन्तामणिमवाप्नोति धेनुकल्पतरुं ध्रुवं स्वर्णराशिमवाप्नोति शीघ्रमेव न संशयः। त्रिसन्ध्यं यः पठेत् स्तोत्रं दशावृत्त्या नरोत्तमः स्वप्ने श्रीभैरवस्तस्य साक्षात् भूत्वा जगद्गुरुः स्वर्णराशि ददात्यस्यै तत्क्षणं नात्र संशयः। अष्टावृत्त्या पठेद्यस्तु सन्ध्यायां वा नरोत्तमं लभते सकलान् कामान् सप्ताहान्नात्र संशयः। सर्वदा यः पठेत् स्तोत्रं भैरवस्य महात्मनः लोकत्रयं वशीकुर्यादचलां लक्ष्मीमवाप्नुयात् न भयं विद्यते क्वापि विषभूतादिसम्भवम् म्रियते शत्रवस्तस्य अलक्ष्मीनाशमाप्नुयात् अक्षयं लभते सौख्यं सर्वदा मानवोत्तमः। अष्टपञ्चाद्वर्णाढ्यो मन्त्रराजः प्रकीर्तितः दारिद्र्यदुःखशमनः स्वर्णाकर्षणकारकः य एन सञ्चयेद्धीमान् स्तोत्रं वा प्रपठेत् सदा महाभैरवसायुज्यं सोऽन्तकाले लभेद्ध्रुवम्। इति श्रीरुद्रयामलतन्त्रे ईश्वरदत्तात्रेयसंवादे स्वर्णाकर्षणभैरवस्तोत्रं सम्पूर्णम्।